भगवते वासुदेवाय। राजोवाच कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञाञ्चोभयवंश्यानां चरितं परमाद्भुतम्। यतोश्च धर्मशीलस्य नितरां मुनिसत्तम तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः। अवतीर्य यदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। निवृत्ततर्षैरुपगीयमानाद्भवौषधाच्छ्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात्। पितामहा मे समरे मरञ्जयैर्देवव्रताद्यातिरथैस्तिमिङ्गिलैः दुरत्यजं कौरवसैन्यसागरं कृत्वा तरन् वत्सपदं स्म यत्प्लवाः। द्रौण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां। जुगोपकुक्षिङ्गत आत्तचक्रो मातुश्च मे यः शरणं गतायाः। वीर्याणि तस्याखिलदेहभाजामन्तर्बहिः पूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च मायामनुष्यस्य वदस्व विद्वन्। रोहिण्यास्तनयः प्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना। कस्मान्मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वा सञ्ज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः। व्रजे वसन् किमकरोन्मधुपुर्यां च केशवः भ्रातरं चावधेत् कंसं मातुरद्धातदर्हणम्। देहं मानुषमाश्रित्य कतिवर्षाणि वृष्णिभिः यदुपुर्यां सहावात्सेत् पत्न्यः कत्यभवन् प्रभोः। एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितम् वक्तुमर्हसि सर्वज्ञः श्रद्दधानाय विस्तृतम्। नैषाति दुस्सहा क्षुन्मान् त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्भोजच्युतं हरिकथामृतम्। सूत उवाच एवं निशम्य भृगुनन्दनसाधुवादं वैयासकिः स भगवानथ विष्णुरातं प्रत्यर्च्य कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवतप्रधानः। श्रीशुक उवाच सम्यग्व्यवसिता बुद्धिस्तव राजर्षि सत्तम वासुदेवकथायान्ते यज्जाता नैष्ठिकीरतिः। वासुदेवकथा प्रश्नः पुरुषां स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोत्रेंस्तत्पादसलिलं यथा। भूमिर्दृप्तनृपव्याजदैत्यानेकशतायुतैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ। गौर्भूत्वाश्रुमुखी खिन्ना क्रन्दन्ते करुणं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत। ब्रह्मा तदुपधार्याथ सह देवैस्तया सह जगाम सत्रिनयनस्तीरं क्षीरपयोनिधेः। तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्थे समाहितः। गिरं समाधौ गगने समीरितान्निशम्य वेधास्त्रिदशानुवाचः। गां पौरुषीं मे शृणुतामराः पुनर्विधीयतामाशु तथैव माचिरम्। पुरैव पुंसावधृतो धराज्वरो भवद्भिरंशैर्यदुषूपजन्यताम् स यावदुर्व्याभरमीश्वरेश्वर स्वकालशक्त्या क्षपयंश्चरेद्भुवि। वसुदेवगृहे साक्षात् भगवान् पुरुषः परः
जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः वासुदेवकलानन्दः सहस्रवदनस्वराट् अग्रतो भविता देवो हरेः प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुनांशेन कार्यार्थे सम्भविष्यति। श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिपतिर्विभुः आश्वास्य च महीङ्गीर्भिः स्वधाम परमं ययौ शूरसेनो यदुपतिर्मथुरामावसन्पुरीम् माथुराञ्छूरसेनांश्च विषयान् बुभुजे पुरा राजधानी ततः साभूत् सर्वयादवभूभुजाम् मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यान्तु कर्हि चिच्छौरिर्वसुदेवः कृतोद्वहः देवक्या सूर्यजा सार्धं प्रयाणे रथमारुहत् उग्रसेनसुतः कंसस्वसुः प्रियचिकीर्षया रश्मीन् हयानाञ्जग्राहरौक्मैरथशतैर्वृतः चतुश्शतं पारिबर्हं गजानां हेममालिनाम् अश्वानामयुतं सार्धं रथानां च 300 दासीनां सुकुमारीणां द्वेषते समलङ्कृते दुहित्रे देवकः प्रादाद्याने दुहितृवत्सलः शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समम् प्रयाणप्रक्रमे तावद्वरवध्वोः सुमङ्गलम् पथि प्रग्रहिणं कंसमाभाष्याः शरीरवाक् अस्यास्त्वामष्टमो गर्भो हन्तायां वहसे बुध इत्युक्तः सखलः पापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणिक्कचे गृहीत तञ्जुगुप्सितकर्माणं नृशंसन्निरपत्रपम् वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेव उवाच श्लाघनीयगुणशूरैर्भवान् भोजयशस्करः स कथं भगिनीं हन्यात् स्त्रियमुद्वाहपर्वणि मृत्युर्जन्मवतां वीरदेहेन सह जायते अद्य वाब्दशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देही कर्मानुगोवशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः व्रजं तिष्ठन् पदैकेन यथैवैकेन गच्छति यथा तृणजलोकैवं देही कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत्किमपि ह्यपस्मृतिः यतो यतो धावति दैवचोदितं मनोविकारात्मकमापपञ्चसु गुणेषु मायारचितेषु देह्यसौ प्रपद्यमानः सह तेन जायते ज्योतिर्यथैवोदकपार्थिवेष्वदः समीरवेगानुगतं विभाव्यते एवं स्वमायारचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति तस्मान्न कस्यचिद्रोहमाचरेत् स तथाविधः आत्मनः क्षेममन्विच्छन्द्रोग्धुर्वै परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुन्नार्हसि कल्याणीमिमां त्वं दीनवत्सलः। श्रीशुक उवाच एवं ससामभिर्भेदैर्बोध्यमानोऽपि दारुणः नन्यवर्तत कौरव्यपुरुषादाननोव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभिः प्राप्तं कालं प्रतिव्योढुमिदं तत्रान्वपद्यत मृत्युर्बुद्धिमतापोह्यो यावद्बुद्धिबलोदयं यद्यसौ न निवर्तेत नापराधोऽस्ति देहिनः
प्रदाय मृत्यवे पुत्रान् मोचये कृपणामि माम् सुता मे यदि जायेरन्मृत्युर्वा न म्रियेत चेत् विपर्ययो वा किन्न स्याद्गतिर्धातुर्दुरत्यजा उपस्थितो निवर्तेत निवृत्तः पुनरापतेत् अग्नेर्यथा दारुवियोगयोगयोरदृष्टतोऽन्यन्न निमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः एवं विमृश्यतं पापं यावदात्मनिदर्शनं पूजयामास वै शौरिर्बहुमानपुरःसरम् प्रसन्नवदनां भोजो नृशंसन्निरपत्रपम् मनसा दूयमानेन विहसन्निदमब्रवीत् वसुदेव उवाच न ह्यस्यास्ते भयं सौम्य यद्वागाः शरीरिणे पुत्रान् समर्पयिष्ये स्याजतस्ते भयमुत्थितम् श्रीशुक उवाच स्वसुर्वधान्निववृते कंसस्तद्वाक्यसारवित् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम् अथ कालमुपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसुषुवे चाष्टौ कन्याञ्चैवानुवत्सरम् कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण सोनृतादतिविह्वलः किं दुःसहन्नु साधूनां विदुषां किमपेक्षितं किमकार्यं कदर्याणां दुस्त्यजं किं धृतात्मनां दृष्ट्वा समत्वं तच्छौरेः सत्ये चैव व्यवस्थितिं कंसस्तुष्टमनाराजन् प्रहसन्निदमब्रवीत् प्रतियातु कुमारो यन्न ह्यस्मादस्ति मे भयम् अष्टमाद्युभयोर्गर्भान् मृत्युर्मे विहितः किल तथेति सुतमादाय ययावानकदुन्दुभिः नाभ्यनन्दत तद्वाक्यमसतो विजितात्मनः नन्दाद्याये व्रजे गोपायाश्चामीशाञ्च जोषितः वृष्णयो वसुदेवाद्या देवक्याद्या यदुस्त्रियः सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनुव्रताः एतत्कंसाय भगवान् शशंसाभ्येत्य नारदः भूमेर्भाराजमानानां दैत्यानां च वधोद्यमम् ऋषेर्विनिर्गमे कंसो यदून्मत्वासुरानिति देवक्या गर्भसम्भूतं विष्णुञ्च स्ववधं प्रति देवकीं वसुदेवं च निगृह्य निगडैर्गृहे जातं जातमहन् पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा घ्नन्ति ह्यसुतृपो लुब्धा राजानः प्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं कालनेमिं यदुभिः सव्यरुध्यत उग्रसेनं च पितरं यदुभोजान्धकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे श्रीकृष्णावतारोपक्रमे प्रथमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।